ओम तत्सत। श्री गणेशाय नमः। श्रीमद्भागवत महापुराणं द्वितीयः स्कन्धः अथ प्रथमोऽध्यायः। ध्यान विधि और भगवान के विराट स्वरूप का वर्णन। ओम नमो भगवते वासुदेवाय। श्री शुक उवाच वरीयाने सते प्रश्नः कृतो लोकहितं नृप आत्मवित्सम्मतः पुंसां श्रोतव्यादिषु यः परः श्रोतव्यादीनि राजेन्द्र नृणां सन्ति सहस्रशः अपश्यतामात्मतत्त्वं गृहेषु गृहमेधिनां निद्रया ह्रियते नक्तं व्यवायेन च वावयः दिवाचार्थे हया राजन् कुटुम्बभरणेन वा देहापत्यकलत्रादिस्वात्मसैन्ये स्वसत्स्वपि तेषां प्रमत्तो निधनं पश्यन्नपि न पश्यति तस्मात् भारत सर्वात्मा भगवानीश्वरो हरिः श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यश्चेच्छता भयम् एतावान् सांख्ययोगाभ्यां स्वधर्मपरिनिष्ठया जन्मलाभः परः पुंसामन्ते नारायणस्मृतिः प्रायेण मुनयो राजन्निवृत्ता विधिसेधतः नैर्गुण्यस्थारमन्ते स्म गुणानुकथने हरेः इदं भागवतं नाम पुराणं ब्रह्मसंहितम् अधीतवान् द्वापरादौ पितुर्द्वैपायनादहं परिनिष्ठितोऽपि नैर्गुण्य उत्तमश्लोकलीलया गृहीतचेता राजर्षे आख्यानं यदधीतवान् तदहं तेऽभिधास्यामि महापौरुषिको भवान् यस्य श्रद्धततामाशु स्यान्मुकुन्दे मतिः सति एतन्निर्विद्यमानानामिच्छतां कुतो भयं योगिनां नृपनिर्णीतं हरेर्नामानुकीर्तनम् किं प्रमत्तस्य बहुभिः परोक्षैर्हायनैरिह वरं मुहूर्तं विदितं घटेत श्रेयसे यतः खट्वाङ्गो नाम राजर्षिर्ज्ञात्वे यत्तामिहायुषः मुहूर्तात् सर्वमुत्सृज्य गतवान् भयं हरिं तवाप्येतरिः कौरव्य सप्ताहं जीवितावधिः उपकल्पय तत्सर्वं तावद्यत्साम्परायिकम् अंतकाले तु पुरुष आगते गतसाध्वशः छिन्द्यादसङ्गशस्त्रेण स्पृहां देहेऽनुये च तं गृहात् प्रव्रजितो धीरः पुण्यतीर्थजलाप्लुतः शुचौ विविक्तयासीनो विधिवत्कल्पितासने अभ्यसेन मनसा शुद्धं त्रिविद्ब्रह्माक्षरं परं मनो यच्छेज्जितश्वासो ब्रह्मबीजमविस्मरन् नियच्छेद्विषयेभ्योक्षान् मनसा बुद्धिसारथिः मनः कर्मभिराक्षिप्तं शुभार्थे धारयेद्धिया तत्रैकावयवं ध्यायेदव्युच्छिन्नेन चेतसा मनो निर्विषयं युक्त्वा ततः किञ्चन न स्मरेत् पदं तत्परमं विष्णोर्मनो यत्र प्रसीदति रजस्तमोभ्यामाक्षिप्तं विमूढं मनयात्मनः यच्छेद्धारणया धीरो हन्ति या तत्कृतं मलं यस्यां सन्धार्यमाणायां योगिनो भक्तिलक्षणः आसु सम्पद्यति योग आश्रयं भद्रमीक्षतः राजोवाच यथा सन्धार्यते ब्रह्मन् धारणा यत्र सम्मता यादृशी वा हरे दासो पुरुषस्य मनोमलम्। श्रीशुक उवाच जितासनो जितश्वासो जितसङ्गो जितेन्द्रियः स्थूले भगवतो रूपे मनः सन्धारयेद्धिया विशेषस्तस्य देहोऽयं स्थविष्ठश्च स्थवीयसाम् यत्रेदं दृश्यते विश्वं भूतं भव्यं भवच्च सत्
आण्डकोशे शरीरेऽस्मिन् सप्तावरणसंयुते वैराजः पुरुषो योऽसौ भगवान् धारणाश्रयः पातालमेतस्य हि पादमूलं पठन्ति पार्ष्णे प्रपदे रसातलं महातलं विश्वसृजोऽथ गुल्फौ तलातलं वै पुरुषस्य जङ्घे द्वैजानुनि सुतलं विश्वमूर्ते रुरुद्वयं वितलं चातलं च महीतलं तज्जघनं महीपते नभस्थलं नाभिसरो गृह्णन्ति उरःस्थलं ज्योतिरनीकमस्य ग्रीवामहरवदनं वै जनोस्य तपोदराटीं विदुरादिपुंसः सत्यं तु शीर्षाणिसहस्रशीर्षणः इन्द्रादयो बाहवयाहुरुस्त्राः करणौ द्विसहस्रोत्रममुष्य शब्दः नासत्यदस्त्रौ परमस्य नाशे घ्राणोऽस्य गन्धो मुखमग्निरिद्धः द्यौदक्षिणे चक्षुर्भूत्पतङ्गः पक्षमाणिविष्णोरहनि उभे च तद्भ्रू विजृम्भः परमेष्ठिधिष्णय मापुस्य तालुरसयेव जिह्वा छन्दास्यनन्तस्य शिरो गृह्णन्ति दष्ट्रायमः स्नेहकलाद्विजानि हासो जनोन्मादकरी च माया दुरन्तशरगो यदपाङ्गमोक्षः व्रीडोत्तरोष्ठोधरयेव लोभो धर्मः स्तनोधर्मपथोऽस्य पृष्ठं कस्तस्य मेढ्रं वृषणौ च मित्रौ कुक्षिः समुद्रागिरयोऽस्थिसङ्घाः नद्योऽस्य नाड्योऽथ तनूरुहाणि महीरुहाभिस्वतनो नृपेन्द्र अनन्तवीर्यः स्वसितं मातरिस्वा गतिर्वयः कर्मगुणप्रवाहः ईशस्य केशान् विदुरं बुवाहान् वासस्तु सन्ध्यां कुरुवरेयभूम्नः अव्यक्तमाहुर्हृदयं मनश्च सच्चन्द्रमाः शरबविकारकोशः विज्ञानशक्तिं महिमामनन्ते शरबात्मनोऽन्तः करणं गिरित्रम् अश्वास्वतरयोष्ट्रगजानखानि शरबे मृगाः पशवः श्रोणिदेशे वयांसि तद्व्याकरणं विचित्रं मनुर्मनीषा मनुजो निवासः गन्धर्वविद्याधरचारणाप्सरः स्वरस्मृतिरसुरानीकवीर्यः ब्रह्माननं क्षत्रभुजो महात्मा बिडूरुदङ्घ्रे श्रितकृष्णवर्णः नानाभिधाभिजगणोपपन्नो द्रव्यात्मकः कर्मवितानयोगः यानसाभिस्वरविग्रहस्य
यः सन्निवेशः कथितो मया ते सन्धार्यतेऽस्मिन् वपुषि स्थविष्ठे मनः स्वबोध्यानयतोऽस्ति किञ्चित् शशरवधिवृत्त्यनुभूतशरव आत्मा यथा स्वप्नजनेक्षितैकः तं सत्यमानन्दनिधिं भजेत नान्यत्र सज्जेत यतयात्मपातः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे महापुरुषसंस्थानुवर्णने प्रथमोत्सवः।